साम कफलक्षण आविलस्तन्तुलस्त्यानः कण्ठदेशेव तिष्ठते सामो बलासो दुर्गन्धः क्षुदुद्गारविघातकृत् मधुकोश माधवनिदान फर्स्ट chapter 5th shloka. If you split this particular shloka, आविलः तन्तुलः स्त्यानः कण्ठदेशे अवतिष्ठते सामो बलासो दुर्गन्धः क्षुद् उद्गार विघातकृत् निराम कफलक्षण फेनवान् पिण्डितः पाण्डुनिस्सारो गन्ध एव च पक्वः स एव विज्ञेयश्छेदवान् वक्त्रसिद्धिकृत् फेनवान् पिण्डितः पाण्डुः निस्सारो अगन्ध एव च पक्वः स एव विज्ञेयः छेदवान् वक्त्रशुद्धिकृत् मधुकोश माधवनिदान फर्स्ट chapter 5th श्लोक.